सर्वसाधनहीनस्य पराधीनस्य सर्वतः पापपीनस्य दीनस्य श्रीकृष्ण शरणं मम। संसारसुखसम्प्राप्ति सन्मुखस्य विशेषतः बहिर्मुखस्य सततं श्रीकृष्ण शरणं मम। सदा विषयकामस्य देहारामस्य सर्वदा दुष्टस्वभावामस्य श्रीकृष्ण शरणं मम। संसारसर्पदष्टस्य धर्मभ्रष्टस्य दुर्मतेः लौकिकप्राप्तिकष्टस्य श्रीकृष्ण शरणं मम। विस्मृतस्वीयधर्मस्य कर्ममोहितचेतसः स्वरूपज्ञानशून्यस्य श्रीकृष्ण शरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृतेः दुर्भावलग्नमनसः श्रीकृष्ण शरणं मम। विवेकधैर्यभक्त्यादिरहितस्य निरन्तरं विरुद्धकरणासक्तेः श्रीकृष्ण शरणं मम। विषयाक्रान्तदेहस्य वैमुख्यहृतसन्मतेः इन्द्रियान्वगृहीतस्य श्रीकृष्ण शरणं मम। एतदष्टकपाठेन एतदुक्तार्थभावनात् निजाचार्यपदाम्बोजसेवको दैन्यमाप्नुयात्। इति श्रीहरिरायाचार्यविरचितं श्रीकृष्णशरणाष्टकम्।